श्रीगुरुभ्यो नमः। हरिः ओम्। अथ घोरकष्टोद्धरणस्तोत्रम्। श्रीपादश्रीवल्लभत्वं सदैव श्रीदत्तास्मान् पाहि देवादिदेव। भावग्राह्या क्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान् नमस्ते। त्वं नो माता त्वं पिता तोदिपस्त्वं त्राता योगक्षेमकृत् सद्गुरुस्त्वं। त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान् नमस्ते। पापं तापं व्याधिमादिं च दैन्यं भीतिं क्लेशं त्वं हरास्तु त्वधन्यम्। त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान् नमस्ते। नान्यत्राता नापि धाता न भर्ता तत्तो देवत्वं शरण्योकहर्ता। कुर्वत्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान् नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं। भावासक्तिं चाखिलानन्दमूर्ति घोरात् कष्टादुद्धरस्मान् नमस्ते। श्लोकपञ्चकमेतदध्यो लोकमङ्गलवर्धनम् प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्।